अथ श्रीमदानंद रामायणे विवाह कांडे ष सर्ग गंधर्वों तथा नागों की बारह कन्याओं का लक्ष्मणादि के पुत्रों के साथ विवाह होने का निश्चय गंधर्व पन्नगा राम कंजानन स्वामीन मोचिता बालिकास्त्वया विवाहानरजस्कानाम् पुत्रैस्त्वम् कर्तुमर्हसि अद्य धन्या वयम् सर्वे नः कुलम् पावनम् कृतम् त्वया राममहाबाहो तारिताः स्मो वयम् प्रभो सप्तजन्मसु यत् कृतमस्ति रघूद्वः अस्माभिस्तेन सम्बन्धस्त्वयाद्य भवतु प्रभो श्रीरामदासोवाच इति तेषाम् वचः श्रुत्वा सीतया स रघूद्वहः अङ्गीकृत्य वचस्तेषाम् अगस्तिम् अवलोकयत् तदा प्राहो कुंभ जन्म राघवम मुनि रामान्याग्रे कुमुदस्य स्वशा नाम ना कुमुदवती त्वय प्राप्तेहि वैकुंठम कुशपत्नी पत्नी भविष्यति चंपिकायाम् नतनयो भविष्यति रघु कुशात पुत्रः कुमुदवत्त्याम् अतिथिस्तु भविष्यति राज्यकर्ता वंशकर्ता सो एव अग्रे भविष्यति अतस् त्वमधुना राम नागकन्याः कुशम्बिना सप्त स्वसप्तपुत्रेभ्यः प्रयच्छो विधिना द्विजैः पञ्चगन्धर्वकन्याश्च यूपकेतुम् कुशम् लवम् विना स्वपञ्चपुत्रेभ्यः प्रयच्छ रघुनन्दना राक्षसेन विवाहेन यूपकेतुः शिशुस्ततः अग्रे पत्नी महानेश करिष्यत्यपराम् शुभाम् एवम् रामसुताः सर्वे स्वस्वस्त्रीभ्याम् यथा सुखम् क्रीडयिष्यन्ति पौत्रास्तान् भविष्यन्ति प्रपौत्रकाः प्रपौत्रस्य प्रपौत्रम् त्वम् दृष्ट्वा सीता समन्वितः सुखम् यास्यसि वैकुण्ठम् बन्धुभिर् नगरी स्थितैः एवम् श्रुत्वा मुनेर्वाक्यमङ्गीकृत्य रघूद्बः तासाम् नामानि पप्रच्छ गन्धर्वान् पन्नगानपि तदाब्रवीत् स गन्धर्वः स्वपुत्रीणाम् सविस्तरात् तासाम् नामानि रामाग्रे पञ्चानाम् सरसस्तटे चन्द्रिका चन्द्रवदना चञ्चला चपला चला एवम् नामानि पञ्चानाम् क्रमेण रघुनन्दनः श्रुत्वावलोकयामास पन्नगांस्तेऽपि चाब्रुवन् कंजानना कञ्जे नेत्र कञ्जांग्री कलिका कमला जयव मालती सप्तकीर्तिताह एवम नामानि पञ्चानां क्रमेण रघुनन्दनह श्रुत्वाताह पुष्पके स्थाप्य तैर अथ प्रभाते श्रीरामः हुत्वा स्नात्वा यथाविधि गन्धर्वपन्नगांश्चापि तदा वचनमब्रवीत् एभिर्जनैर्मया साकम् विवाहार्थम् रसातलम् नैव योग्यम् समागन्तुम् मर्त्यलोकनिवासिना तस्माच्छृणुध्वम् मद्वाक्यम् सुहृदः सकलाः शुभम् यूयम् गत्वा निजस्थानम् स्वस्त्रीभिश्च सुहृज्जनैः आगन्तव्यम् विवाहार्थम् अयोध्याम् मे यथा सुखम् अधुनाहम् तु गच्छामि पूरी मग्गरेखणे नहीं बिहायसा विमाने न पता का ध्वजमालिना तथे तिराम बचना ते रामोपि मुनि ना ताबिर बालिका भी सुताई स्त्रिया बिहायसा पुष्पकस्तो यय उपश्यन् वनानि सः अयोध्यां प्रहरेणैव मुदा प्रापोरघुद्भः नीराजितः पुरस्त्रीभिः विवेशो निजमन्दिरम वशिष्ठगेहताः सर्वाः प्रेशया मासरागवः अथ रामः सभामध्ये सौमित्रिमिदमब्रवीत् आकारणीया राजानः सुहृदश्च मुनीश्वराः सान्तःपुराः सपौराश्च स्वस्वजानपदैः सह श्रृङ्गारणीयायोध्येयम् परिखाः सप्त सादरम् शोधनीयास्तथा सौधसमूहेषु सुधाशुभा देयाचित्राणि लेख्यानि प्रासादेषु समन्ततः देवालयेषु सर्वेषु सुधा देया मनोरमा लेखनीयानि चित्राणि वलयः स्थाप्यताम् पृथक् बन्धनीयाः पताकाश्च रोपणीया ध्वजा अपि समन्ततस्तोरणानि बन्धनीयानि लक्ष्मणा वेद्यः कार्या रुक्ममय्यो बन्धनीयाश्च मण्डपाः शृङ्गारणीया हस्त्यश्व शिविकाश्च सहस्रशः गन्धर्वेभ्यः पन्नगेभ्यो वस्तुम् गेहानि वै पृथक् कुरुष्व नूतनान्यन्नवस्त्राद्यैः पूरितानि च अन्यच्चापि यथा योग्यम् यद्यज्जानासि लक्ष्मण तत्तत्कुरुष्व यन्नोक्तम् मया तव रघूद्भः तद्रामवचनम् श्रुत्वा तथेत्युक्त्वा स लक्ष्मणः तथा चकार तत्सर्वम् यथा रामेण शिक्षितः अथ गन्धर्वराजस्तु तथा मयि सप्तपन्नगाः सुहृदिभिः सावरोधास्ते ययुः शीघ्रम् उदान्विताः सर्पमानववेण हस्तश्वरथ संस्था गंधर्वाश्चा सैन्य केवनमु तो ततस्तागता प्रत्युगम्य रूद्व नावाद्याद नृत्यैरप्सरसाम् पुरीम् नीत्वा संस्थापयामास विस्तीर्णेषु गृहेषु सः अथ तैरेकदा रामः सभायाम् संस्थितः सुखम् ज्योतिर्विदः समाहूय वशिष्ठं तत्पुरोधसः पृथ् विवाह कर्म सहूर्ता नति मंगला सम्यचारस वर्ष मध्य स विस्तर ज्योतिर्बिदा प्रोचुर्मुहूर्ता सौख्यदान पक्षांतरेण वैशाखे दव मुहूर्त शुभ तथा ददु मुहूर्तौ द्वौ ज्येष्ठे पक्षान्तरेण ते द्वावेव मार्गशीर्षेऽपि त्रीन्माघे फाल्गुनेऽपि च एवम् द्वादश नारीणाम् चक्रुर्लग्नो लवस्याथाङ्गदस्यापि विवाह तैर्श्चितौ जोतिर्वशिष्ठन वैशाखे राघवाग्रता तो पुष्करस्य पुष्क विवाह तैर्श्चित ज्येष्ठे मासी क्रमेण पक्षे पक्षे पृथक पृथक् तक्षस्याथ सुवाहोश्च विवाहौ मार्गशीर्षके पक्षान्तरेण रामाग्रे ज्योतिर्विद्भिर्विनिश्चितौ यूपकेतोरङ्गदस्य चित्रकेतोर्विनिश्चिताः माघमासे विवाहाश्च ज्योतिः शास्त्रविशारदैः पुष्करस्याथ तक्षस्य सुबाहोः फाल्गुने शुभे विवाहा निश्चिताः शिष्य रामाग्रे गणकैस्तदा एवम् विनिश्चिताः सर्वे विवाहाद्वादशक्रमात् ज्योतिर्विद्भिर्निश्चिताश्च श्रुत्वा ता नर्चयद्विभुः इति श्रीशतकोटिरामचरितान्तर्गते श्रीमदानन्दरामायणे वाल्मीकीये विवाहकाण्डे द्वादशविवाहविनिश्चयो नाम षष्ठः सर्गः